श्रीगणेशाय नमः। अथ श्री पंचदेवता स्तोत्रम्। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णु शम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु। अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णु शम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णु सूर्यान् नमाम्यहम्। नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान्। कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम्। सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये। हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु। अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम्। एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान्। कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णु शम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम्। एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम्। दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम्।
नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहं सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहं सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहं सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान्
वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान्नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवाविष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवाविष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवाशम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवाविष्णु गणेशाख्यान् नमाम्यहम्
सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णुशिवा शम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान्
लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहं दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहं नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवाविष्णु गणेशाख्यान् नमाम्यहं सूर्यविष्णुशिवाशम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहं दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहं नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवाविष्णु गणेशाख्यान् नमाम्यहं सूर्यविष्णुशिवाशम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेशविष्णुसूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भुशिवासूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णुशिवासूर्य हेरम्बान् प्रणमाम्यहं दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहं नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवाविष्णु गणेशाख्यान् नमाम्यहं सूर्यविष्णुशिवाशम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना
भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह
दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिवविष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन
साम्बे नैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बे नैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु विघ्नराजाभिधान् सुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकं वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तीन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभावेन साम्बे नैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यात्महौजसः विष्णुशम्भु शिवा सूर्य गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षणतत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवाशङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युत गणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनून् देवान् सेवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्यविष्णु शिवा शम्भु
विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोहसिद्धये हरौ हरे तीक्ष्णकरे गणेशे शक्तौ न भेदो जगदादिहेतुषु अधः पतन्तेषु भिदां दधाना भाषान्त एवं यततोच्यताश्रमाः। श्रीपञ्चदेवार्पणमस्तु।